शिवपञ्चाक्षरस्तोत्रं नागेन्द्रहाराय त्रिलोचनाय भस्माङ्गरागाय महेश्वराय नित्याय शुद्धाय दिगम्बराय तस्मै नकाराय नमः शिवाय मन्दाकिनीसलिलचन्दनचरेचिताय नन्दीश्वरप्रमथनाथमहेश्वराय मन्दारपुष्पबहुपुष्पसुपूजिताय तस्मै मकाराय नमः शिवाय शिवाय गौरीवदनाजवृन्द सूर्याय दक्षाध्वरणाशकाय श्रीनीलकण्ठाय वृषाध्वजाय तस्मै सिकाराय नमः शिवाय वसिष्ठकुम्भोद्भवगौतमार्या मुनींद्रदवाचित शेखराय चंद्राक वैश्वानरलोचनाय वकाराय नमः शिवाय यक्षास्वरूपाय जटाधराय पिनाकहस्ताय सनातनाय दिव्याय देव स्मै यकाराय नमः शिवाय पञ्चाक्षरमिदं पुण्यं यः पठेत् शिवसन्निधो शिवलोकमवाप्नोति शिवेन सह मोदते नागेन्द्रहाराय त्रिलोचनाय भस्माङ्गरागाय महे य नित्याय शुद्धाय दिगम्बराय तस्मै नकाराय नमः शिवाय मन्दाकिनीसलिलचन्दनचरेचिताय नन्दीश्वर प्रमथनाथ महेश्वराय मंदारपुषुष्पुजताय मकाराय नम शिवाय शिवाय गौरी सूर्याय वृंद सूरय दक्षाधरणशा श्रीनीलकंठा वृषध्वजा तस्म सिाय नम शिवाय वसेष्ठ कुकुंभोभवगौतमार मुनीन्द्रदवार्चित शेखराय चंद्राक वैश्वानरलोचनाय तस्म वकाराय नम शिवाय यक्षास्वरूपाय जटाधराय पिनाकहस्ताय सनातनाय दिव्याय देवाय दिगम्बराय तस्मै यकाराय नमः शिवाय पञ्चाक्षरमिदं पुण्यं यः पठेत् शिव शिवलोकमवाप्नोति शिवेन सह मोदते नागेन्द्रहाराय त्रिलोचनाय भस्माङ्गरागाय महेश्वराय नित्याय शुद्धाय दिगम्बराय तस्मै नकाराय नमः शिवाय मन्दाकिनीसलिलचन्दनचरेचिताय नन्दीश्वरप्रमथनाथमहेश्वराय मन्दारपुष्पबहुपुष्पसुपूजिताय तस्मै मकाराय नमः शिवाय शिवाय गौरी शिवायौरीदना जंद सूरिया श्रीनीलकंठाय श्रीनीलकृष्ध्वजा तस्म सिकाराय नम शिवाय वसेष्ठ कुकुंभोदवगौतम आया मुनीन्द्रदेवार्चितशेखराय चन्द्रार्कवैश्वानरलोचनाय तस्मै वकाराय नमः शिवाय यक्षस्वरूपाय जटाधराय पिनाकहस्ताय सनातनाय दिव्याय देवाय दिगम्बराय तस्मै यकाराय नमः शिवाय पञ्चाक्षरमिदं पुण्यं यः पठेत् शिव शिवलोकमवाप्नोति शिवेन सह मोदते नागेन्द्रहाराय त्रिलोक स्माङ्गरागाय महेश्वराय नित्याय शुद्धाय दिगम्बराय तस्मै नकाराय नमः शिवाय मन्दाकिनी सलिलचन्दनचरेचिताय नन्दीश्वरप्रमथनाथमहेश्वराय मन्दारपुष्पबहुपुष्पसु पूजिताय तस्मै मकाराय नमः शिवाय शिवाय गौरीवदनाजवृन्द सूर्याय दक्षा द्वरणसकाय श्रीनीलकंठाय वृसा ध्वजाय तस्मै सकाराय नमः शिवाय वशिष्ठ कुंभोद भव गौतमार्या मुनिन्द्र देव शेखराय चन्द्रार्क वैश्वानरलोचनाय तस्मै वकाराय नमः शिवाय यक्षास्वरूपाय जटाधराय पिनाकहस्ताय सनातनाय दिव्याय देव तस्मै यकाराय नमः शिवाय पञ्चाक्षरमिदं पुण्यं यः पठेत् शिव शिवलोकमवाप्नोति शिवेन सह मोदते नागेन्द्रहाराय त्रिलोचनाय भस्माङ्गरागा राय नित्याय शुद्धाय दिगम्बराय तस्मै नकाराय नमः शिवाय मन्दाकिनी मन्दार नन्दीश्वरप्रमथनाथमहेश्वराय मन्दारपुष्पबहुपुष्प पशुपूजिताय मकाराय नम शिवाय शिवाय गौरी सूर्याय वृंद सकाय दक्षाधरणशा श्रीनीलकृष्ध्वजा तस्म सिाय नम शिवाय शेखराय कुकुंभोभवगौतमार मुनीन्द्रदेवाचित्राकश्वानरलोचनाय तस्म व काराय नम शिवाय यक्षास्वरूपाय जटाधराय पिनाकहस्ताय सनातनाय दिव्याय देवाय दिगम्बराय तस्मै यकाराय नमः शिवाय पञ्चाक्षरमिदं पुण्यं यः पठेत् शिव शिवलोकमोती शिवेन सह